रमे, कः एषः वृक्षः? अयं तु वटवृक्षः प्रतीयते। किं न पश्यसि, अस्य दीर्घाः शाखाः पृथिवीं स्पृशन्ति। आं पश्यामि, वट एव अयं, परन्तु कोऽयं ऋषिः बालकः च? आचार्य आगच्छति, तामेव पृच्छामः। आचार्ये, कोऽयं ऋषिः? पाठं पठित्वा ज्ञास्यामः। आचार्ये, कुतः गृहीतः एषः पाठः? छान्दोग्य उपनिषदः। आचार्ये, उपनिषदः किं भवति? उपनिषदः नाम ते ग्रन्थाः येषु अमूल्यम् आत्मज्ञानम् उपदिष्टम्। एवम् अतीव उत्सुकाः वयम् एतं पाठं पठितुम्।